नमो नमः। पूर्वं वयं छन्दश्च इत्यादि दृष्टवन्तः। अद्य वयं षडीव्यवहारं प्रारप्स्यामः। षडी नाम किं? षडी नाम सोपानानि। सोपानव्यवहारः इति कथितुं शक्यते। तर्हि अस्मिन् पूर्वं तु सङ्कलितम् आगच्छति। सङ्कलितं कथं कार्यं? सङ्कलितं नाम किं? तद् नाम 9 पर्यन्तस्य सङ्कलितम्, 8 पर्यन्तस्य सङ्कलितं, 100 पर्यन्तं सङ्कलितं नाम 1 अधिकं 2 अधिकं 3 अधिकं 4 अधिकम् इति कश्चन अङ्कपर्यन्तं कथं कार्यम् इत्यस्य सूत्रम् अधुना भास्कराचार्यः वदति। तर्हि अस्य सूत्रं वदामि। सैकपदघ्नपदार्धमथैकाद्यङ्कयुति किल सङ्कलिताख्या। तर्हि अत्र सामान्यतया अहम् एकम् उदाहरणं स्वीकरोमि यत् 10 पर्यन्तस्य सङ्कलितं किम्। तर्हि एतत् अन्तिमं यद् भवति तस्य स्वरूपम् अस्य अस्ति। मध्ये अधिकं 6 अधिकं 7 इति आगच्छति। तर्हि अन्ते यद् भवति तस्य पद इति संज्ञा। पद एवं तर्हि सैकपदघ्न एकेन सहित पदघ्न पदार्थम् अथ एकाद् अङ्कयुतिः सङ्कलिताख्या। तत् सङ्कलितं भवेत् इत्युक्ते अत्र 5 11 गुणितं 5 इत्युक्ते 55 इति लब्धम्। एतद् अस्माकं 10 पर्यन्तस्य सङ्कलितम् अस्ति। तर्हि अस्य ग्रन्थस्य उदाहरणं पश्यामः। एकादीनां नवान्तानां पृथक् सङ्कलितानि मे तेषां सङ्कलितैक्यानि चाचक्ष्व सकलनृतं। तर्हि एकादीनां नव अन्तानां पृथक् पृथक् सङ्कलितानि मे आचक्ष्व। तर्हि अत्र 1 तः 9 पर्यन्तं सङ्कलितानि आचक्ष्व तथा सङ्कलितैक्यानि अपि आचक्ष्व। सङ्कलितैक्यस्य सूत्रं वयम् अग्रिमपर्याये द्रक्ष्यामः। अस्य 9 पर्यन्तं सङ्कलितम् अधुना पश्यामः। 1 गुणितं 1 अधिकं 1 गुणितं अर्धम्। अत्र 2 अधिकं 1 अधिकं गुणितं 2 भक्तं 2 3 अधिकं 1 गुणितं 3 भक्तं 2। तत्र सर्वत्र एवमेवं साधनीयं। 4 अधिकं 1 गुणितं 4 भक्तं 2। पुनः 5 अधिकं 1 गुणितं 5 भक्तं 2। पुनः 6 गुणितं 6 अधिकं 1 गुणितं 6 भक्तं 2। पश्चात् 7 अधिकं 1 गुणितं 7 भक्तं 2। पश्चात् पुनः 8 अधिकं 1 गुणितं 8 भक्तं 2। 9 अधिकं 1 गुणितं 9 भक्तं 2। सर्वत्र साधनीयम्। अत्र जातं 2 गुणितं अर्धम् 1 इति अस्य सङ्कलितम्। अस्य पुनः 3 गुणितं 2 भक्तं 2 इत्युक्ते अस्य अपवर्तनं भूत्वा 1 इति लब्धम्। 3 अस्य सङ्कलितम्। पुनः 3 अधिकं 1 4 गुणितं 3 भक्तं 2 2 6 इति 3 पर्यन्तं सङ्कलितं। पश्चात् अत्र चतुर्भिः 5 गुणितं 4 भक्तं 2 इत्युक्ते 2 इत्युक्ते 10 इति 4 पर्यन्तं सङ्कलितं।
षड् गुणितं पञ्च भुक्तं द्वयं त्रयम् एकं पञ्चदश पञ्चपर्यन्तमस्ति। अधुना सप्त गुणितं त्रयम् एतत् षड्पर्यन्तं सङ्कलितं जातम्। अधुना अष्ट गुणितं सप्त भुक्तं द्वयं चत्वारि इति चत्वारि गुणितं सप्त इत्युक्ते अष्टविंशतिः। तथा नव गुणितं अष्टानाम् अर्धम् इत्युक्ते चत्वारि एतत् अष्टपर्यन्तं सङ्कलितं। तथा दश गुणितं नव भुक्तं द्वयं इति नवपर्यन्तं सङ्कलितम्। तर्हि अग्रिमपर्याये वयं सङ्कलितैक्यं द्रक्ष्यामः। नमो नमः।